Good morning, my dear students. How are you? I know that all are fine. Today, let us continue the lesson Kantake Naiva Kantakam. Aham janami bhavantaha sarve kushalaha smaha. Adhuna vayam sarve Kantake Naiva Kantakam iti patham pathamaha. Bhavantaha sarve pathantu. द्वितीय पर्णम् व्याघ्रः जलं पीत्वा पुनः व्याधम् अवदत्। व्याघ्रः जलं पीत्वा पुनः व्याधम् अवदत्। शमय मे पिपासा साम्प्रतं बुभुक्षितो अस्मि। इदानीम् अहं त्वां खादिष्यामि। चञ्चलः उक्तवान्, अहं त्वत्कृते धर्मम् आचरितवान्। त्वया मिथ्याभणितम्। त्वं मां खादितुम् इच्छसि। व्याघ्रः अवदत्। अरे मूर्ख, क्षुधार्ताय किमपि अकार्यं न भवति। सर्वः स्वार्थं समीहते। चञ्चलः नदीजलम् अपृच्छत्। नदीजलम् अवदत्। एवमेव भवति। जनाः मयि स्नानं कुर्वन्ति। वस्त्राणि प्रक्षालयन्ति। तथा च मलमूत्रादिकं विस्तृज्य निवर्तन्ते। वस्तुतः सर्वः स्वार्थं समीहते। चञ्चलः वृक्षम् उपगम्य अपृच्छत्। वृक्षः अवदत्। मानवाः अस्माकं छायायां विरमन्ति। अस्माकं फलानि खादन्ति। पुनः कुठारैः प्रहृत्य अस्मभ्यं सर्वदा कष्टं ददाति। यत्र कुत्रापि छेदनं कुर्वन्ति। सर्वः स्वार्थं समीहते। समीपे एका लोमशिका बदरीगुल्मानां पृष्ठे नीलीना एतां वार्तां शृणोति स्म। समीपे एका लोमशिका बदरीगुल्मानां पृष्ठे नीलीना एतां वार्तां शृणोति स्म। सा सहसा चञ्चलम् उपसृत्य कथयति। का वार्ता मामपि विज्ञापय। सः अवदत् अहः मातृस्वसः अवसरे त्वं समागतवती। मया अस्य व्याघ्रस्य प्राणाः रक्षिताः। मया अस्य व्याघ्रस्य प्राणाः रक्षिताः।
परम एषः मामेव खादितुम् इच्छति। परम एषः मामेव खादितुम् इच्छति। तदनन्तरं सः लोमशिकायै निखिलां कथां न्यवेदयत्। सः लोमशिकायै निखिलां कथां न्यवेदयत्। लोमशिखा चञ्चलम् अकथयत्। लोमशिका चञ्चलम् अकथयत्। बाढं त्वं जालं प्रसारय। बाढं त्वं जालं प्रसारय। पुनः सा व्याघ्रम् अवदत्। पुनः सा व्याघ्रम् अवदत्। केन प्रकारेण त्वम् एतस्मिन् जाले बद्धः इति अहं प्रत्यक्षं द्रष्टुम् इच्छामि। केन प्रकारेण त्वम् एतस्मिन् जाले बद्धः इति अहं प्रत्यक्षं द्रष्टुम् इच्छामि। व्याघ्रः तद् वृत्तान्तं प्रदर्शयितुं तस्मिन् जाले प्राविशत्। व्याघ्रः तद् वृत्तान्तं प्रदर्शयितुं तस्मिन् जाले प्राविशत्। लोमशिका पुनः अकथयत्। साम्प्रति पुनः पुनः कुर्दनं कृत्वा दर्शय। साम्प्रति सम्प्रति पुनः पुनः कुर्दनं कृत्वा दर्शय। सः तथैव समाचरत्। अनारतं कुर्दनेन सः श्रान्तः अभवत्। अनारतं कुर्दनेन सः श्रान्तः अभवत्। जाले बद्धः सः व्याघ्रः क्लान्तः सन् निस्सहायो भूत्वा तत्र अपतत्। जाले बद्धः सः व्याघ्रः क्लान्तः सन् निस्सहायो भूत्वा तत्र अपतत्। प्राणभिक्षाम् इव च अयाचत्। प्राणभिक्षाम् इव च अयाचत। लोमशिका व्याघ्रम् अवदत्। लोमशिका व्याघ्रम् अवदत्। सत्यं त्वया भणितं सर्वः स्वार्थं समीहते। सत्यं त्वया भणितं सर्वः स्वार्थं भणीयते। स्वार्थं समीहते। अधुना वयं सर्वे नूतनशब्दानां पश्यामः। व्याधः शिखा शिकारी बहेलिया। स्वीयां स्वयं की दौर्भाग्यात् दुर्भाग्य से। बद्धः बंध हुआ बंधा हुआ। पलायनं पलायन करना भाग जाना। न्यवेदयत नी अधिक अवेदयत निवेदन किया। मोचयिष्यसी मुक्त करोगे छुड़ाओगे। निरसारयत नी ही अधिक असारयत निरसारयत निकाला। क्लांत थका हुआ। इन दिस वे वी हैव कंप्लीटेड द रीडिंग ऑफ द लेसन कंटके नैव कंटकम। ऑल ऑफ यू रीड दिस 5 टाइम्स एंड राइट इन योर नोटबुक। टुडे कंप्लीट ओनली these new words. Tomorrow we will see other remaining new words. Then the explanation will start. Okay students, goodbye, take care. I think so all are doing studies. Take care of your health. Wear mask and then only go outside. Sanitize your hands every time. Okay, thank you.